श्रीमन्नारायणीयं दशकं 35 नीतशुग्रीवमैत्रीं तदनु हनुमता दुन्दुबे कायमुच्चैः क्षिप्त्वाङ्गुष्ठेन भूयो लुलुवितयुगपत् पत्रिणा सप्त सालान् हत्वा शुग्रीवघातोत् यतम् अतुलबलं वालिनं व्याजवृत्या वर्षावेलामनैषीर्विरहतरलितस्त्वं मतङ्गाश्रमान्ते सुग्रीवे नानुजोक्त्या सभयमभियता व्यूहितां वाहिनीं तां रुक्षाणां वीक्ष्य दिक्षु धृतमतदयिता मार्गना यावनं राम सन्देशञ्चाङ्गुलीयं पवनसुतकरे प्रादिशो मोदशाली मार्गे मार्गे ममार्गे कपिभिरपि तदा त्वत्प्रिया सप्रयासै त्वद्वार्ता कर्णनोत्यद् गरुधुरुजव सम्पाति वाक्य प्रोतीर्णर्नोदिरन्तर् नगरि जनकजां वीक्ष्य तद्वाङ्कुलीयं प्रक्षुध्यो ध्यानमक्ष शपन च नरन सोळबन्धो तदास्यं दृष्ट्वा प्लिष्ट्वा च लङ्कां झटिति स हनुमान् मौलिरत्नं तधौ ते त्वं सुग्रीवाङ्गदादि प्रबलकपिचमो चक्र विक्रान्तभूमि चक्रोभिक्रम्य पारे जलधि निशिशरेन् द्रानुजा श्रीयमानः तत्प्रोक्तां शत्रुवार्तां रहसि निशमयन् प्रार्थना पार्थ्यरोष प्रास्ताग्ने यास्त्रतेजस्त्रः सदु दधिगिरा लब्धवान् मध्यमार्गम् कीशैराशान्तरोपा हृतगिरिनिकरैः सेतुमाधाप्य यातोऽन्यामर्द्यदंश्रा नखशिखरिशिला सालशस्त्रै स्वसैन्यै व्याकुर्वन् सानुजस्त्वं समरभुवि परं विक्रमं चक्रजेत्रा वेगान्नागास्त्रबद्धः पतगपतिघरुन् मारुधैर्मोचितो भू सौमित्री त्वत्र शक्ति प्रहृति गलदसुर्वात जानीत शैल ग्राणात् प्राणानुपेतो व्यकृणुत कुसृति श्लाघिनं मेघनादं मायाक्षोभेषु वैभीषणवचनहृत स्तम्भनः कुम्भकर्णं सम्प्राप्तं कम्पितोर्वी तलमखिलचमो भक्षिणं व्यक्षिणोस्त्वं गृह्णन् जम्भारि सम्प्रेक्षितरथकवचौ रावणे नाभियुध्यन् ब्रह्मास्त्रेणास्य बिन्धन् गलततिमबलाम् अग्निशुद्धां प्रगृह्णन् देवश्रेणीवरोज्जीवितसमरमृतैरक्षतैर्वृक्षसङ्गैः लङ्काभर्त्रा च साकं निजनगरमगा सप्रिय पुष्पकेन प्रीतो दिव्याभिषेकैरयुतसमधिकान् वत्सरान् पर्यरंसीत् मैथिल्यां पापवाचा शिव शिव किल तां गर्भिणीम् अभ्यहासी शत्रुघ्नेनार्धयित्वा लवननिशिचरं प्रार्थय शूत्रपाशं तावद् वाल्मीकिगेहे कृतवसतिः उपासूत सीता सुतौ ते वाल्मीकेस्त्वत्सुधोद्घाबितमधुरकृतेर् आज्ञया यज्ञवाटे सीतां त्वयि आप्तु कामे क्षितिमविशदसौ
त्वञ्च कालार्तितो भू हेतो सौमित्रिगाति स्वयमत सरयू मग्ननिःशेषभृत्यैः साकं नाकं प्रयातो निजपदमगमो देववैकुण्ठमाद्यम् सोऽयं मर्त्यावतारः तव खलु नियतं मर्त्य शिक्षार्थमेवं विश्लेषार्थिर्निरागः त्यजनमपि भवेत् कामधर्मातिशक्त्या नो चेत् स्वात्मानुभूते क्वनु तव मनसो विक्रिया चक्रपाणे सत्वं सत्वैकमूर्ते पवनपुरपते व्याधुनो व्याधितापान् सत्वं सत्वैकमूर्ते पवनपुरपते व्याधुनो व्याधितापान् सत्वं सत्वैकमूर्ते पवनपुरपते व्याधुनो व्याधितापान् श्रीहरये नमः श्री పొన్ను గురువాయూరప్పనే శరణం శ్రీ చోటానికరే భగవతి అమ్మయే శరణం ఆనంద చిన్మయనే శరణం నారాయణ అఖిల గురు భగవన్ నమస్తే సర్వత్ర గోవింద నామ సంకీర్తనం గోవింద గోవింద